ओम श्री गणेशाय नमः। अथ श्री लक्ष्मी नारायण कवचम्। श्री भैरव उवाच। अधुना देवी वक्ष्यामि लक्ष्मी नारायणस्य ते कवचं मंत्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान्। यस्य धारणमात्रेण ब्रह्मा लोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः। सूर्यस्तेजो निधिर्देवी चन्द्रर्मास्तारकेश्वरः वायुश्च बलवान् लोके वरुणो यादसाम्पतिः। कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः। यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान्। जघान रावणादींश्च किं वक्ष्येऽहमतः परम्। कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः। त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः। रमा बीजं पराशक्तिस्तारं कीलकमीश्वरी। भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। विनियोगः ॐ अस्य श्रीलक्ष्मीनारायणकवचस्य शिवः ऋषिः त्रिष्टुप्छन्दः। श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। पूर्णेन्दुवदनं पीत वसनं कमलासनं लक्ष्म्याश्रितं चतुरबाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवोऽवतु मे मस्तकं शशिरोरुहं। ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। हसः नेत्रोऽवताल्लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः। अं आं इं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हसौ लक्ष्मी नृसिंहकः। ॐ आं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं जं झं पातु कृष्णं लक्ष्मी लक्ष्मीश्वर प्रभु। टं ढं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे हसः लक्ष्मी गदाधरः। शं सं शं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृतं। लं शः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। ङं यं णं नं मं मे पातु लक्ष्मीशः सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु। यमो मां दक्षिणे पातु नैऋत्यां नैऋतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुतम्। उत्तरे धनदः पाया दैशान्यामीश्वरोऽवतु। वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः। अनन्तः पार्थदो नित्यं मूर्ध्वे ब्रह्मावताच्च मां। दशदिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः। प्रभाते पातु मां विष्णुर मध्याह्ने वासुदेवकः। दामोदरोऽवतात्सायं निषादौ नरसिंहकः। सङ्कर्षणोऽर्धरात्रिव्यात् प्रभाते व्यात् त्रिविक्रमः। अनिरुद्ध सर्वकालं
विश्वक्सेनश्च सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं हसः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं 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 हः सहौ हः सहौ वह्निर्वतान् माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधां लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगतसारं रहस्यं त्रिदिवोकसां दशवारं पठेद्रात्रौ व्रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्ये लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मनमुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेद्मोक्षं ससाधकः गन्धाष्टकेन विलिखे द्रवौ भूर्जे जपन्मनो पीतसूत्रेण संवेष्ट्यं सवर्णेनाथ वेष्टयेत् धारयेद् गुटिकां मूर्ध्नीं लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गनां सावधनीयान् कण्ठदेशे लभेत् पुत्रांश्चिरायुषः गुरुपदे शतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्ष्य पुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिशान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वा तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचेलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वरमं गोपनीयं स्वयोनिवत् पूर्णेन्दुवदनं पीत वसनं कमलासनं लक्ष्म्याश्रितं चतुरबाहुं लक्ष्मीनारायणं भजे ॐ वासुदेवोऽवतु मे मस्तकं शशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः हसः नेत्रोऽवताल्लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः अं आं इं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हसौ लक्ष्मी नृसिंहकः ॐ आं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः चं छं जं झं पातु कृष्णं लक्ष्मी लक्ष्मीश्वर प्रभु तं ढं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे हसः लक्ष्मी गदाधरः शं सं शं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृतं लङ्क्ष्यः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् ङं यं णं नं मं मे पातु लक्ष्मीशः सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वहनौ सदावतु
यमो मां दक्षिणे पातु नैऋत्यां नैऋतिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत उत्तरे धनदः पाया देशान्यामीश्वरोऽवतु वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः अनन्तः पार्थदो नित्यं मूर्ध्वे ब्रह्मावताच्च मां दशदिक्षु सदा पातो लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर मध्याह्ने वासुदेवकः दामोदरोऽवतात्सायं निषादो नरसिंहकः सङ्कर्षणोऽर्धरात्रिव्यात् प्रभाते व्यात्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं हसः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं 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 हः सहौ हः सहौ वह्निर्वतान् माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधां लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगतसारं रहस्यं त्रिदिवोकसां दशवारं पठेद्रात्रौ व्रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्ये लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मनमुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेद्मोक्षं ससाधकः गन्धाष्टकेन विलिखे द्रवौ भूर्जे जपन्मनो पीतसूत्रेण संवेष्ट्यं सवर्णेनाथ वेष्टयेत् धारयेद् गुटिकां मूर्ध्नीं लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गनां सावधनीयान् कण्ठदेशे लभेत् पुत्रांश्चिरायुषः गुरुपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्ष्य पुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिशान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वा तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचेलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वरमं गोपनीयं स्वयोनिवत् पूर्णेन्दुवदनं पीत वसनं कमलासनं लक्ष्म्याश्रितं चतुरबाहुं लक्ष्मीनारायणं भजे ॐ वासुदेवोऽवतु मे मस्तकं शशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः हसः नेत्रोऽवताल्लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः अं आं इं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हसौ लक्ष्मी नृसिंहकः ॐ आं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः
कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभां तकः चं छं जं झं पातु कृष्णं लक्ष्मी लक्ष्मीश्वर प्रभु तं ढं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे हसः लक्ष्मी गदाधरः शं सं शं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृतं लं शः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् ङं यं णं नं मं मे पातु लक्ष्मीशः सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां नैऋतिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत उत्तरे धनदः पाया देशान्यामीश्वरोऽवतु वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः अनन्तः पार्थदो नित्यं मूर्ध्वे ब्रह्मावताच्च मां दशदिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर मध्याह्ने वासुदेवकः दामोदरोऽवतात्सायं निषादौ नरसिंहकः सङ्कर्षणोर्धरात्रिव्यात् प्रभाते व्यात्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं हसः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं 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 हः सहौ हः सहौ वह्निर्वतान्माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधां लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगतसारं रहस्यं त्रिदिवोकसां दशवारं पठेद्रात्रौ व्रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्ये लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मनमुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेद्मोक्षं ससाधकः गन्धाष्टकेन विलिखे द्रवौ भूर्जे जपन्मनो पीतसूत्रेण संवेष्ट्यं सवर्णेनाथ वेष्टयेत् धारयेद् गुटिकां मूर्ध्नीं लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गनां सावधनीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः गुरुपदे शतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्ष्य पुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिशान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वा तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचेलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वरमं गोपनीयं स्वयोनिवत् पूर्णेन्दुवदनं पीत वसनं कमलासनं लक्ष्म्याश्रितं चतुरबाहुं लक्ष्मीनारायणं भजे ॐ वासुदेवोऽवतु मे मस्तकं शशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः
हसः नेत्रोऽवताल्लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहो मे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः अं आं इं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हसौ लक्ष्मी नृसिंहकः ॐ आं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभां तकः चं छं जं झं पातु शिष्णं लक्ष्मी लक्ष्मीश्वर प्रभु तं ढं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे हसः लक्ष्मी गदाधरः शं सं शं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृतं लं शः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् ङं यं णं नं मं मे पातु लक्ष्मी सह सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां नैऋतिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुतम् उत्तरे धनदः पाया देशान्यामीश्वरोऽवतु वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः अनन्तः पार्थदो नित्यं मूर्ध्वे ब्रह्मावताच्च मां दशदिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर मध्याह्ने वासुदेवकः दामोदरोऽवतात्सायं निषादौ नरसिंहकः सङ्कर्षणोऽर्धरात्रिव्यात् प्रभाते व्यात्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं हसः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं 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 हः सहौ हः सहौ वह्निर्वतान्माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतेदं कवचं दिव्यं वज्रपञ्जरकाभिधां लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगतसारं रहस्यं त्रिदिवोकसां दशवारं पठेद्रात्रौ व्रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्ये लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मनमुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेद्मोक्षं ससाधकः गन्धाष्टकेन विलिखे द्रवौ भूर्जे जपन्मनो पीतसूत्रेण संवेष्ट्यं सवर्णेनाथ वेष्टयेत् धारयेद् गुटिकां मूर्ध्नीं लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गनां सावधनीयान् कण्ठदेशे लभेत् पुत्रांश्चिरायुषः गुरुपदे शतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्ष्य पुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती
विनानेन न सिद्धिशान् मन्त्रस्यास्य महेश्वरीं सर्वागमरहस्याढ्यं तत्त्वा तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचेलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वरमं गोपनीयं स्वयोनिवत् पूर्णेन्दुवदनं पीत वसनं कमलासनं लक्ष्म्याश्रितं चतुरबाहुं लक्ष्मीनारायणं भजे ॐ वासुदेवोऽवतु मे मस्तकं शशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः हसः नेत्रोऽवताल्लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः अं आं इं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हसौ लक्ष्मी नृसिंहकः ॐ आं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभां तकः चं छं जं झं पातु शिष्णं लक्ष्मी लक्ष्मीश्वर प्रभु तं ढं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे हसः लक्ष्मी गदाधरः शं सं शं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृतं लं शः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् ङं यं णं नं मं मे पातु लक्ष्मीशः सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां नैऋतिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुतम् उत्तरे धनदः पाया देशान्यामीश्वरोऽवतु वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः अनन्तः पार्थदो नित्यं मूर्ध्वे ब्रह्मावताच्च मां दशदिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर मध्याह्ने वासुदेवकः दामोदरोऽवतात्सायं निषादौ नरसिंहकः सङ्कर्षणोर्धरात्रिव्यात् प्रभाते व्यात्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं हसः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं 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 हः सहौ हः सहौ वह्निर्वतान्माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधां लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगतसारं रहस्यं त्रिदिवोकसां दशवारं पठेद्रात्रौ व्रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्ये लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मनमुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि
यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेद्मोक्षं ससाधकः गन्धाष्टकेन विलिखे द्रवभूर्जे जपन्मनो पीतसूत्रेण संवेष्ट्य सवर्णेनाथ वेष्टयेत् धारयेद् गुटिकां मूर्ध्नीं लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सावधनीयान् कण्ठदेशे लभेत् पुत्रांश्चिरायुषः गुरुपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्ष्य पुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिशान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वा तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचेलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वरमं गोपनीयं स्वयोनिवत् पूर्णेन्दुवदनं पीत वसनं कमलासनं लक्ष्म्याश्रितं चतुरबाहुं लक्ष्मीनारायणं भजे ॐ वासुदेवोऽवतु मे मस्तकं शशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः हसः नेत्रोऽवताल्लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः अं आं इं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हसौ लक्ष्मी नृसिंहकः ॐ आं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभां तकः चं छं जं झं पातु कृष्णं लक्ष्मी लक्ष्मीश्वर प्रभु तं ढं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे हसः लक्ष्मी गदाधरः शं सं शं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृतं लं शः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् ङं यं णं नं मं मे पातु लक्ष्मीशः सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां नैऋतिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुतम् उत्तरे धनदः पाया देशान्यामीश्वरोऽवतु वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः अनन्तः पार्थदो नित्यं मूर्ध्वे ब्रह्मावताच्च मां दशदिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर मध्याह्ने वासुदेवकः दामोदरोऽवतात्सायं निषादौ नरसिंहकः सङ्कर्षणोर्धरात्रिव्यात् प्रभाते व्यात्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं हसः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः
ह्रीं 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 हः हा सहौ हः सहौ वह्निर्वतान् माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतेदं कवचं दिव्यं वज्रपञ्जरकाभिधां लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगतसारं रहस्यं त्रिदिवोकसां दशवारं पठेद्रात्रौ व्रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्ये लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मनमुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेद्मोक्षं ससाधकः गन्धाष्टकेन विलिखे द्रवौ भूर्जे जपन्मनो पीतसूत्रेण संवेष्ट्यं सवर्णेनाथ वेष्टयेत् धारयेद् गुटिकां मूर्ध्नीं लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गनां सावधनीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः गुरुपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्ष्य पुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिशान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वा तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचेलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वरमं गोपनीयं स्वयोनिवत् पूर्णेन्दुवदनं पीत वसनं कमलासनं लक्ष्म्याश्रितं चतुरबाहुं लक्ष्मीनारायणं भजे ॐ वासुदेवोऽवतु मे मस्तकं शशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः हसः नेत्रोऽवताल्लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः अं आं इं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हसौ लक्ष्मी नृसिंहकः ॐ आं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभां तकः चं छं जं झं पातु कृष्णं लक्ष्मी लक्ष्मीश्वर प्रभु टं ढं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे हसः लक्ष्मी गदाधरः शं सं शं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृतं लं शः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् नं यं णं नं मं मे पातु लक्ष्मीशः सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वहनौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां नैऋतिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुतम् उत्तरे धनदः पाया देशान्यामीश्वरोऽवतु वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः
सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः अनन्तः पार्थदो नित्यं मूर्ध्वे ब्रह्मावताच्च मां दशदिक्षु सदा पातो लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर मध्याह्ने वासुदेवकः दामोदरोऽवतात्सायं निषादो नरसिंहकः सङ्कर्षणोऽर्धरात्रिव्यात् प्रभाते व्यात्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं हसः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं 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 हः सहौ हः सहौ वह्निर्वतान् माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधां लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगतसारं रहस्यं त्रिदिवोकसां दशवारं पठेद्रात्रौ व्रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्ये लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मनमुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेद्मोक्षं ससाधकः गन्धाष्टकेन विलिखे द्रवौ भूर्जे जपन्मनो पीतसूत्रेण संवेष्ट्यं सवर्णेनाथ वेष्टयेत् धारयेद् गुटिकां मूर्ध्नीं लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गनां सावधनीयान् कण्ठदेशे लभेत् पुत्रांश्चिरायुषः गुरुपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्ष्य पुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिशान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वा तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचेलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वरमं गोपनीयं स्वयोनिवत् पूर्णेन्दुवदनं पीत वसनं कमलासनं लक्ष्म्याश्रितं चतुरबाहुं लक्ष्मीनारायणं भजे ॐ वासुदेवोऽवतु मे मस्तकं शशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः हसः नेत्रोऽवताल्लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः अं आं इं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हसौ लक्ष्मी नृसिंहकः ॐ आं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभां तकः चं छं जं झं पातु शिष्णं लक्ष्मी लक्ष्मीश्वर प्रभु टं ढं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरु
नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानू ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे हसः लक्ष्मी गदाधरः शं सं शं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत लं शः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् ङं यं णं नं मं मे पातु लक्ष्मी शः सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां नैऋतिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत उत्तरे धनदः पाया देशान्यामीश्वरोऽवतु वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः अनन्तः पार्थदो नित्यं मूर्ध्वे ब्रह्मावताच्च मां दशदिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर मध्याह्ने वासुदेवकः दामोदरोऽवतात्सायं निषादौ नरसिंहकः सङ्कर्षणोर्धरात्रिव्यात् प्रभाते व्यात्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं हसः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं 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 हः सहौ हः सहौ वह्निर्वतान्माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधां लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगतसारं रहस्यं त्रिदिवोकसां दशवारं पठेद्रात्रौ व्रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्ये लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मनमुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेद्मोक्षं ससाधकः गन्धाष्टकेन विलिखे द्रवौ भूर्जे जपन्मनो पीतसूत्रेण संवेष्ट्यं सवर्णेनाथ वेष्टयेत् धारयेद् गुटिकां मूर्ध्नीं लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गनां सावधनीयान् कण्ठदेशे लभेत् पुत्रांश्चिरायुषः गुरुपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्ष्य पुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिशान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वा तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचेलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वरमं गोपनीयं स्वयोनिवत् पूर्णेन्दुवदनं पीत वसनं कमलासनं लक्ष्म्याश्रितं चतुरबाहुं लक्ष्मीनारायणं भजे ॐ वासुदेवोऽवतु मे मस्तकं शशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः हसः नेत्रोऽवताल्लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु
देवो लक्ष्मी जनार्दनः नारायणाय बाहो मे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः अं आं इं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हसौ लक्ष्मी नृसिंहकः ॐ आं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभां तकः चं छं जं झं पातु शिष्णं लक्ष्मी लक्ष्मीश्वर प्रभु तं ढं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे हसः लक्ष्मी गदाधरः शं सं शं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृतं लं शः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् नं यं णं नं मं मे पातु लक्ष्मीशः सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां नैऋतिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुतम् उत्तरे धनदः पाया देशान्यामीश्वरोऽवतु वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः अनन्तः पार्थदो नित्यं मूर्ध्वे ब्रह्मावताच्च मां दशदिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर मध्याह्ने वासुदेवकः दामोदरोऽवतात्सायं निषादौ नरसिंहकः सङ्कर्षणोर्धरात्रिव्यात् प्रभाते व्यात्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं हसः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं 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 हः सहौ हः सहौ वह्निर्वतान्माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधां लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगतसारं रहस्यं त्रिदिवोकसां दशवारं पठेद्रात्रौ व्रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्ये लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मनमुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेद्मोक्षं ससाधकः गन्धाष्टकेन विलिखे द्रवौ भूर्जे जपन्मनो पीतसूत्रेण संवेष्ट्यं सवर्णेनाथ वेष्टयेत् धारयेद्गुटिकां मूर्ध्नीं लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गनां सावधनीयान् कण्ठदेशे लभेत् पुत्रांश्चिरायुषः गुरुपदे शतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्ष्य पुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिशान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वा तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचेलाय दुरात्मने
दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वरमं गोपनीयं स्वयोनिवत् पूर्णेन्दुवदनं पीत वसनं कमलासनं लक्ष्म्याश्रितं चतुरबाहुं लक्ष्मीनारायणं भजे। ॐ वासुदेवोऽवतु मे मस्तकं शशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः हसः नेत्रोऽवताल्लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः अं आं इं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं ह्रीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हसौ लक्ष्मी नृसिंहकः ॐ आं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभां तकः चं छं जं झं पातु शिष्णं लक्ष्मी लक्ष्मीश्वर प्रभु टं ढं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानु ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे हसः लक्ष्मी गदाधरः शं सं शं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृतं लं शः पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् ङं यं णं नं मं मे पातु लक्ष्मी सह सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां नैऋतिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत उत्तरे धनदः पाया देशान्यामीश्वरोऽवतु वज्रशक्तिदण्डखड्ग पाशयष्टिध्वजाङ्किताः सशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः अनन्तः पार्थदो नित्यं मूर्ध्वे ब्रह्मावताच्च मां दशदिक्षु सदा पातु लक्ष्मीनारायणः प्रभुः प्रभाते पातु मां विष्णुर मध्याह्ने वासुदेवकः दामोदरोऽवतात्सायं निषादौ नरसिंहकः सङ्कर्षणोऽर्धरात्रिव्यात् प्रभाते व्यात्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्यूते विवादे शत्रुसङ्कटे ॐ ह्रीं हसः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं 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 हः सहौ हः सहौ वह्निर्वतान्माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं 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 शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतेदं कवचं दिव्यं वज्रपञ्जरकाभिधां लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगतसारं रहस्यं त्रिदिवोकसां दशवारं पठेद्रात्रौ व्रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्ये लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मनमुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपूरितस्तूर्णं लभेद्मोक्षं ससाधकः गन्धाष्टकेन विलिखे द्रवौ भूर्जे जपन्मनो
पीतसूत्रेण संवेष्ट्य सवर्णेनाथ वेष्टयेत् धारयेद्गुटिकां मूर्ध्नीं लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्याशु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सावधनीयान् कण्ठदेशे लभेत् पुत्राश्चिरायुषः गुरुपदेशतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्ष्य पुरश्चर्या फलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिशान् मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वा तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचेलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वरमं गोपनीयं स्वयोनिवत्